नमो भगवते वासुदेवाय। राजोवाच व्रतं पुंसवनं ब्रह्मन् भवता यदुदीरितं तस्य वेदितुमिच्छामि येन विष्णुः प्रसीदति। श्रीशुक उवाच शुक्ले मार्गशिरे पक्षे योषिद्भर्तुरनुज्ञया आरभेत व्रतमिदं सार्वकामिकमादितः निशम्य मरुताञ्जन्म ब्राह्मणाननुमन्त्र्य च स्नात्वा शुक्लदती शुक्ले वसीतालङ्कृताम्बरे पूजयेत् प्रातराशात् प्राग्भगवन्तं श्रिया सह अलन्ते निरपेक्षाय पूर्णकामनमोऽस्तु ते। महाविभूतिपतये नमः सकलसिद्धये यथा त्वं कृपया भूत्या तेजसा महिनौजसा जुष्ट ईशगुणैः सर्वैस्ततोऽसि भगवान् प्रभुः विष्णुपत्नि महामाये महापुरुषलक्षणे प्रिये धामे महाभागे लोकमातर्नमोऽस्तु ते। ॐ नमो भगवते महापुरुषाय महानुभावाय महाविभूतिपतये सह महाविभूतिभिर्बलिमुपहराणीति अनेनाहरहर्मन्त्रेण विष्णोरावाहनार्घ्यपाद्योपस्पर्शन स्नानवास उपवीत विभूषण गन्धपुष्पधूपदीपोपहाराद्युपचारांश्च समाहित उपाहरेत्। हविष्येषन्तु जुहुयादनले द्वादशाहुतीः। ॐ नमो भगवते महापुरुषाय महाविभूतिपतये स्वाहेति। श्रियं विष्णुञ्च वरदावाशिषां प्रभवावुभौ भक्त्या सम्पूजयेन्नित्यं यदीच्छेत् सर्वसम्पदः प्रणमेद्दण्डवद्भूमौ भक्तिप्रह्वेण चेतसा दशवारं जपेन्मन्त्रं ततस्तोत्रमुदीरयेत्। युवान्तो विश्वस्य विभो जगतः कारणं परम् इयं हि प्रकृतिः सूक्ष्मा मायाशक्तिर्दुरत्यया तस्या अधीश्वरः साक्षात् त्वमेव पुरुषः परः त्वं सर्वयज्ञ इज्येयं क्रियेयं फलभुग्भवान् गुणव्यक्तिरियं देवी व्यञ्जको गुणभुग्भवान् त्वं हि सर्वशरीर्यात्मा श्रीशरीरेन्द्रियाशया नामरूपे भगवती प्रत्ययस्त्वमपाश्रयः यथा युवान् त्रिलोकस्य वरदौ परमेष्ठिनौ तथा मवुत्तमश्लोकसन्तु सत्यामहाशिषः इत्यभिष्टूय वरदं श्रीनिवासं श्रिया सह तन्निस्सार्योपहरणं दत्त्वा च मनमर्चयेत्। ततस्तु वीतस्तोत्रेण भक्तिप्रह्वेण चेतसा यज्ञोच्छिष्टमवघ्राय पुनरभ्यर्चयेद्धरिम् पतिं च परया भक्त्या महापुरुषचेतसा प्रियैस्तैस्तैरुपनमेत् प्रेमशीलः स्वयं पतिः बिभ्र्यात् सर्वकर्माणि पत्न्या उच्चावचानि च कृतमेकतरेणापि दम्पत्योरुभयोरपि पत्न्यां कुर्यादनर्हायां पतिरेतत्समाहितः विष्णोर्व्रतमिदं बिभ्रन्न विहन्यात् कथञ्चन विप्रान् स्त्रियो वीरवते स्रग्गन्धबलिमण्डनैः अर्चेदहरहर्भक्त्या देवं नियममास्थितः उद्वास्य देवं स्वेधाम्नि तन्निवेदितमग्रतः अद्यादात्मविशुद्ध्यर्थं सर्वकामर्धये तथा
एतेन पूजाविधिना मासान् द्वादशहायनं नीत्वाथोपचरेत् साध्वी कार्तिके च रमेहनि श्वोभूतेप उपस्पृश्य कृष्णमभ्यर्च्य पूर्ववत् पयश्रितेन जुहुयाच्चरुणा सह सर्पिषा पाकयज्ञविधानेन द्वादशैवाहुतेः पतिः आशिषः शिरसादाय द्विजैः प्रीतैः समीरिताः प्रणम्य शिरसा भक्त्या भुञ्जीत तदनुज्ञया आचार्यमग्रतः कृत्वा वाग्यतः सह बन्धुभिः दद्यात्पत्न्यै चरोश्चेषं सुप्रजस्त्वं सुसौभगम् एतच्चरित्वा विधिवद्व्रतं विभोरभीप्सितार्थं लभते पुमानिह स्त्रीत्वेतदास्थाय लभेत सौभगं श्रियं प्रजाञ्जीवपतिं यशो गृहम् कन्या च विन्देत समग्रलक्षणं वरं त्ववीराहत किल्बिषागतिम् मृतप्रजा जीवसुता धनेश्वरी सुदुर्भगा सुभगारूपमग्र्यम् विन्देद्विरूपा विरुजा विमुच्यते य आमयावीन्द्रियकल्पदेहम् एतत्पठन्नभ्युदये च कर्मण्यनन्ततृप्तिः पितृदेवतानाम् तुष्टाः प्रयच्छन्ति समस्तकामान् होमावसाने हुतभुक्श्रीर्हरिश्च राजन्वहन्मरुताञ्जन्मपुण्यं दितेर्व्रतं चाभिहितं महत्ते इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां षष्ठस्कन्धे पुंसवनव्रतकथनं नामैकोनविंशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।